खड्गं शक्रगदेषु चापपरिघं शूलं भुशुण्डिं शिरः शङ्खं संरोधतिं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलास्मद्युतिमस्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तं मधुं कैटभम् अक्षस्रक्परशं गदेशुकुलिशं पद्मं धनुषकुण्डिकाम् दण्डं शक्तिमसिं सचर्मजलजं घण्टं सुराभाजनम् शूलं पाशसुदर्शने च दधतिं हस्तैः प्रसन्नाननाम् सेवे शैरिभमरदिनिमिहां महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतिं घनं दविलसत् चेतांशुतुल्यप्रभां गौरी देहसमुद्भवं त्रिजगताम् आधारभूतां महाम् पूर्वामात्र सरस्वतीमनुभजे सम्भादिदैत्यार्दिनीम् संवादिदैत्यार्दिनीं महादेव्यै नमः।